The 19th Stabakam is Abhiti Stabakam or Abhaya Pradhana Stabakam. This Stabakam has 30 slokams. It instructs us that Mahalakshmi is the one who removes our bhiti or fears all the time. The poet lists 30 types of fears that a Chetanam has that are banished by her. He also reveals how Pirati removes these multitudes of fears through her many compassionate acts and through her Vatsalyam, which is Swabhavikam or natural for her. Shri Venkatadhvari विरचितं श्री लक्ष्मीसहस्रम् अभीतिस्तबकः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। अभयं भयमित्येतत् उभयं सर्वदेहिनां यत्सेवा तदभावाभ्यां तामहं श्रियमाश्रये। अभयं भयमित्येतत् उभयं सर्वदेहिनां यत्सेवा तदभावाभ्यां तामहं श्रियमाश्रये। भजामि तां त्वां भवरोगभीतिं पयोधिकन्ये परिहर्तुकामः। वह्नेर्भयं वायुभुवो ययैवन्यवारि तस्मच्च निशाचरीणाम्। प्रह्लादस्य भयं विनेतुमचिरादेकस्य शोकस्पृशो लोकस्यैव भयङ्करं तव पतिर्जग्राह सिंहं वपुः। त्रैलोक्यम्ब तदीयकोपदहनज्वालस्तु वेलातिगाः चाटोक्तैरमृतैर्निवार्य भवति चक्रे जगन्निर्भयम्। अशरणजनक्लेशालोकक्षणोपनतोद्गतेः स तव हृदयं म्लानेर्भीतो जगत्पतिरिन्दिरे। अहह भीते क्षाम्यन्नागसहस्रमजस्रमभयमुभयोरारात्तेभ्यः प्रयच्छति लोकयोः। मुक्तस्त्वया मुह्यति सत्त्वसङ्गतः सर्वाम्बयुक्तं खलु सत्त्वसङ्गतः। यस्त्वामुपासीत भयाति चञ्चलां चित्रं स धन्यो न भयाति चञ्चलः। वन्देत मन्देतरनित्यबोध नन्दे मुकुन्देष्टपुरन्द्रियस्त्वाम्। अत्रासमत्रासनमेति सैंहं चित्राममुत्रापि स याति रुद्धिम्। कारागारादपि किल भृशं तापदे पापदेहे हन्ता हन्ता मतिमति विपन्मिश्रितामाश्रितानाम्। पारावाराधिपतितनये मदृशामिदृशानाम् हित्वा हित्वा त्रिजगति गतिर्नेतरा कातराणाम्। भावी यस्मिन् भगवति भवद्दृष्टिलेशः कृतार्थे त्रासोऽन्यासोपहत विपदस्तस्य न स्यात्कुतोऽपि। अस्मिन्नर्थे जननि सुरसा सिंहिकादेरभीतो लङ्कायामप्यविहतगति रामदासः प्रमाणम्। जनिमृतिजरा भीष्मात् ग्रीष्मातपोग्रतवाद्भवात् जननि न वयं वित्रस्यामस्त्वदङ्कमुपश्रिताः। सति बलिवदालम्बे स्याद्दुर्बलोऽप्यकुतो भयः। त्रसति मृगयो किं वा पद्मे मृगो विधुमाश्रितः। अनाघ्राता श्रौता स्मृतिभिरुपदिष्टश्च कमले समीचामाचारैरपि च विदिता धर्मनिचयाः। कथङ्कारं घोरं निरयमतियायामिति भयम्। जहामि स्मृत्वा ते जगदवनवत्सल्यजलधेः विवित्सा मत्सर्यस्फुरणदुरहङ्कारगुहना पिशाचेभ्यो बिभ्यज्जगदभयदानैकनिरताम् नुतां भूतेशाज्जैरपगमितरक्षो गणमदाम् प्रपद्ये दासस्त्वां परमपुरुषप्राणदयिते। जन्तोर्हन्त त्रिलोकी जननि तव समाराधना साधनेषु व्यापारेष्वभिमुख्यत्यजन भजनयोर्भीत्य भीति भवेताम्। सुग्रीवं वालिभङ्गे तदहितदमनानन्मुखं रामकोपात् भीतं पश्चात्तदास्तावहनगतभियं तत्र दृष्टन्तयामः। रक्षस्तोमोऽप्यखिल भयकृत् राघवः प्राणकान्ते त्रासोत्पत्त्यै न खलु भवति त्वत्पदाब्जानुकूले। कष्टं मातस्तृणमपि भिये कल्पते त्वत्प्रतीपे प्राच्ये साक्षी पवनतनयः पश्चिमे काकयेकः। कान्तारे महतीव संश्रुतिपथे हन्त भ्रमन्तश्चिरम् विष्णो प्रेयसि वा नरायिव नरा वेलाति गग्लानयः। सम्पातेरिव सन्मते रथगुरोर्बुद्ध्वा स्थितिं तावकीम् आज्ञालङ्घनभीतिमम्बजहति प्राज्ञाहरे स्वामिनः। पादाब्जं भजनादिकर्मणि सुरैर्यस्यैव कर्मे कृतम् यो धत्तेऽर्कयमेन्द्रवह्निमरुतां भीतावपादानताम् तस्याप्यम्बसकृत्कृतप्रपदनस्तेऽस्मीति याचञ्जनोऽप्यावासार्पणसम्प्रदन्यमयते देवि प्रसादेन ते। आरोदुं किल यत्सनीडममरा बिभ्यत्यहि द्विण्मुखाः तद्ब्रह्मापि तवाश्रयेण सुलभीकर्तुं न भीतोऽस्म्यहम्। लेढुं दाडिमकल्परत्नखचितं राज्ञः किरीटं रमे किं वा सर्वदुरासदस्य दयिता केलीषु कस्त्रस्यति। दातव्या स्वयमेव दाशरथये देवीति यो वीतभीः अग्रेसग्रहमग्रजस्य कथयन्नार्थो दशास्यानुजः। तस्मै त्वद्दयितेन दत्तमभयं प्राज्यं च राज्यं रमे यत्स्वल्पं व्यसनं भवेत्तव कृते तद्भूयसे श्रेयसे। तव साधुवर्ष्मनवसारसालये भवसागरन्तरवसादमेयुषाम् अभयाय भात्य शुभया तु दीप्तिहृत् प्रभया सुवर्णनिभया मनोरमम्। प्रत्यासीदति मृत्युरन्वहमहो गत्या गतिभ्यं रवेः पापीयानहमस्मि पापिनि जने कोऽपि च वैवस्वतः। हा किं वा भवतेति वेङ्कटपते क्रीडासखित्रस्य ते मह्यं गर्ह्यतमाय मातरभयं देयं दयालो स्वयम्। परब्रह्मः प्राणप्रणयिनि हरब्रह्ममघवन् मुखानां लेखानामपि भयमभीतिश्च भवतः। निमेषोन्मेषाभ्यां तव जननि दृष्ट्योरिति महान्। अयं घण्टाघोषः कैह विमृशेनन्मनमपरम्। गणार्तौ कार्तान्तः कदननिपुणः किङ्करगणो भ्रमद्भिर्लोकाम्बक्रुधमिव वमद्भिश्च नयनैः प्रगल्भां दुर्भीतिं प्रथयति यथा मेन बहुधा। तदा सीतापाङ्गैः प्रसभमनुगृह्णातु भवती। तत्तत्पापौ गजपरतया दारुणैस्तन्यमाना। यां या श्रुत्वा मुनिवचनतो यातनाश्चेतनानाम् कामं बीतः कमलनिलये कम्पमानाखिलाङ्गो विश्वस्य त्वामहमशरणो विश्वधात्रीं प्रपद्ये। देशे काले सततविकृते देवि देहस्य वृत्ते दृष्टे शौरे रघजुषियने तीक्ष्णकोपे च चित्ते भीतिः प्रादुर्भवति महती शक्तिमत्या भवत्याः। कारुण्यार्द्रे मृदुनि हृदये चिन्तिते हन्तधैर्यम् बाधन्ते विषया बहिः सततमप्यन्तस्तु कामादयः। त्रातृं हन्त विपन्नमर्णवसुते धात्रादयोऽप्यक्षमाः। शक्तो यद्यपि केशवः स तु दुरारभ्यः स्वयं मद्विधैः इत्युद्वेगवतो मम क्लमहरा लोका त्वमेका गतिः। वाल्मीकौ तमसन्वयो बलरिपौ भूयास्तरामन्यवो योगस्ते यमसङ्गतिर्दृढगदा वाप्तिस्तु नारायणे। रुद्रे क्षुद्रहितक्रमो भवकृतं दुःखं रतिप्रेयसि त्रासः कुत्सितमौक्तिकेषु न पुनः त्वत्संश्रितेष्विन्दिरे। हन्तप्राकृतचक्षुरद्य विषये व्यापिन्यनिर्वाच्यताम् प्राप्ते विश्वजनिस्थितिक्षयपुषि ब्रह्मण्यनन्याश्रये। मातस्त्वामभयं विधातुमुषिता मन्ये प्रतिष्ठामहम् तस्मिंस्ते दरमन्तरं भवति चेत् कस्यात्र न स्याद्भयम्। दशमुखसहजं तं देविनं नार्थवो वाप्युदितमुखविकारं भीतमप्यूष्मणाप्तम् अकुरुत रघुवीरस्त्वत्प्रसादप्रभावात् अभयवितरणेन क्षिप्रमानन्दसान्द्रम्। अल्पश्रुतेभ्य इव राशिमनादिवाचा मंहस्ततिभ्य इव बिभ्यतमर्भकन्ते पुण्यैः पुराणवचनैरिव वीक्षणैस्त्वयि मुच्छैर्नृसिंहसखिमामुपबृंहयेताः। दुष्कालानुगुणक्रमैः श्रुतिपथाविष्कारनिष्कासकैः निष्कारुण्यतमैस्तुरुष्कयवनैर्निष्कार्णनस्त्रासिभिः कञ्जावासिनि तत्समैरपि जनैः संजायमानं भयम् त्वं जालेन दृशां हितारयसि नः कञ्जानिवम्भोनिधिम्। काकाभयप्रदेति प्रश्नो यद्वाचकः समस्तपदः स्वयमुत्तरतां दत्ते रमा समस्तोत्तरा विराजति सा। काकाभयप्रदेति प्रश्नो यद्वाचकः समस्तपदः स्वयमुत्तरतां धत्ते रमा समस्तोत्तरा विराजति सा। इति श्रीमद्वेङ्कटाध्वरि विरचिते श्रीलक्ष्मीसहस्रे अभीतिस्तबकः। कवितार्किकसिंहाय कल्याणगुणशालिने। श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।